गच्छति बालकः पठनार्थं विद्यालयं गच्छति। पन्तजी पार्टिसिपेंट मध्ये म्यूट ऑन एंट्री अपि करोतु। अस्तु, बालकाः किमर्थं नदीं गच्छन्ति? बालकाः स्नानार्थं नदीं गच्छन्ति। बालकाः स्नानार्थं नदीं गच्छन्ति। महिला आरोग्यार्थं योगाभ्यासं करोति। महिला करोति करोति। समीचीनं। तु किमर्थं? यथा पठनार्थं, जीवनार्थं, भोजनार्थं, जलपानार्थं, स्पष्टं, पठनार्थं, ज्ञानार्थं। समीचीनम्। अभ्यासं कुर्मः। वयम् आस्मः दीक्षा जी तो हो गई थी 21 जी। दीक्षा शर्मा 21 जी वदति वा? जी, महिला किमर्थं योगाभ्यासं करोति? महिला आरोग्यर्थं योगा आसनाभ्यां करोति। आरोग्यार्थं। बालकाः किमर्थं नदीं गच्छन्ति? बालकः स्नानार्थं नदीं गच्छन्ति। सुन्दरं। बालकः किमर्थं विद्यालयं गच्छति? बालकः पाठनार्थं विद्यालयं गच्छति। पठनार्थं। बालकः किमर्थं पठति? बालकः ज्ञानार्थं पठति। सुन्दरं। भवती किमर्थं पठति? अहं ज्ञानार्थं पठामि। सुन्दरं, धन्यवादः। चारुलता जी, भवती किमर्थं संस्कृतं पठति? अहं ज्ञानार्थं संस्कृतं पठामि। सुन्दरं। भवती किमर्थं आरोग्यं पठति? इत्युक्ते आरोग्य चिकित्सालये पठति। तत् इत्युक्ते भवती किमर्थं वैद्या भवितुम् इच्छति? किमर्थं वैद्या भवितुम् इच्छति? अहं ज्ञानार्थं। अस्तु, अहं ज्ञानार्थं वैद्या भवितुम् इच्छामि। भवती किमर्थं खादति? अहम फिर क्या पूछा आपने? किमर्थं खादति? अहम जीवनार्थं खादामि। भवती किमर्थं भ्रमणार्थं गच्छति? अहम आनंदार्थं भ्रमणाय गच्छामि। भ्रमणाय अथवा भ्रमणार्थं गच्छामि। सुन्दरं। भवती किमर्थं पठति? अहं ज्ञानार्थं पठामि। अस्तु, धन्यवादः। भावना खत्री जी, भवती वदति वा? यस सर। भवती किमर्थं खादति? अहम जीवनार्थं खादामि। खादामि। जीवनार्थम् अथवा जीवनस्य रक्षणार्थम् अपि वक्तुं शक्नुमः। सुन्दरं। भवती किमर्थं विद्यालयं गच्छति? अहं ज्ञानार्थं विद्यालयं गच्छामि।
सुन्दरं। भवती किमर्थं पुस्तकं पठति? अहं ज्ञानार्थं पुस्तकं पठामि। भवती किमर्थं प्रातः भ्रमणं करोति? अहम् आरोग्यार्थं प्रातः प्रातः। भ्रमणं करोमि। सुन्दरं, धन्यवादः। आं धन्यवादः, महोदय। शोभनम्। तो एवं वयं सप्तककारान् पठितवन्तः। प्रथमं किमस्ति? किं, कुत्र, कति, कदा, कुतः, कथं, किमर्थम्। स्पष्टम्? एतेषां स्मरणम् अपि कुर्वन्तु। किं, कुत्र, कति, कदा, कुतः, कथं, किमर्थम्। किं, कुत्र, कति, कदा, कुतः, कथं, किमर्थम्। किं, कुत्र, कति, कदा, कुतः, कथं, किमर्थम्। किसको याद हो गया किं, कुत्र, कति, कदा, कुतः, कथं, किमर्थम्? कोई अस्ति जिसको याद हो गया? अहं वदामि, हस्तम् उपरि करोतु। अस्तु, नाम पृच्छामि अहम्। आयुषी 20 जी वदति वा? किं, कुत्र, कति, कदा? किं कुत्र कति कदा किं कुत्र कति कुतः? कदा कुत्रः किम् अर्थं कुतः, कथं, किमर्थम्। कुतः, कथं, किमर्थम्। सुन्दरम्। अर्जुन कुमार जी, भवान् वदति वा? अंजलि भंडारी जी, अंजलि भंडारी 9। जी सर। हाँ, सर वदतु। किं, कुत्र, कति, कदा? किम कुत्र कदिवता। तो क्या बताना है? ये सप्त ककाराः बताने हैं आपने। 7 ककार कौन कौन से हमने अभी पढ़े? सॉरी सर, अभी जस्ट ज्वाइन हुआ है, मेरा नेट नहीं चल रहा था तो मुझे नहीं पता। सॉरी सर। ओके, डोंट वरी, बी हैप्पी। अस्तु, अनन्या प्रजापति जी, आप बताएंगे? अनन्या जी प्रजापति, रोल नंबर 7। हाँ जी, यस सर। बताइए बताइए। किम, कुत्र? किम, कुत्र, कदी और किमर्थम, कदा और इन सब का यूज किया सर। अस्तु, ठीक अस्ति, धन्यवादः। अब जो है म्यूट करो तो चिंता नास्ति। अब एक टास्क अस्ति। 7 लकार में कौन एक एक वाक्य बोल सकता है? जैसे किम में, कुत्र में, कति में, कदा में। यथा उदाहरणम अहम वदामि। भवतः नाम किम? भवान कुत्र पठति? भवतः गृहे कति जनाः सन्ति? भवान कदा मंदिरं गच्छति? भवान कुतः जलम आनयति? भवतः स्वास्थ्यं कथम अस्ति? और अंतिमम किमर्थम अस्ति? भवान किमर्थम पठति? स्पष्टम? ऐसे 7 वाक्य कौन बोल सकते हैं? ये एक टास्क है। यह वक्तुमिच्छति सः अनम्यूट कृत्वा स्वयमेव वदतु। ओपन टास्क अस्ति। अहं 10 पर्यन्तं गणनां करोमि। यदि कोऽपि न वदति तदा अग्रे चलामः। अस्तु, काउंटिंग स्टार्ट। 1 2 3 4 5 6 7 8 9 10 समाप्तम्। अस्तु, तो कोई भी जो है टास्क को पूरा नहीं कर पाए
तो इसमें असफलता है शिक्षकस्य, मम असफलता, है ना। अब बोर्ड वदति न, यथा बोर्ड भवन्ति, सीबीएसई बोर्ड अस्ति, स्टेट बोर्ड भवन्ति, वो बोलते हैं कि छात्र फेल अगर होता है तो उसमें छात्र की असफलता नहीं है, उसमें किसकी असफलता है, शिक्षक की असफलता है। तो अतः मम असफलता अस्ति यत् अहं सम्यक्तया अभ्यासं न कारितवान्। चिंता नास्तु, अग्रे करिष्यामः। शनै पंथा शनै कंथा, शनै पर्वतलंघनम, शनै विद्या शनै वित्तम, पंचेतानि शनै शनै। पंत महोदय जी 15 मिनट पहले बता देना, फिर 5 मिनट में समेट कर समाप्तम करिष्यामः। 15 मिनट हो जाएंगे। अस्तु, तो अग्रे चलामः। इदानीं जननी जनकस्य कृते भोजनं ददाति। जननी जनकस्य कृते भोजनं ददाति। जननी कस्य कृते भोजनं ददाति? जननी जनकस्य कृते भोजनं ददाति। स्पष्टम? कृते अर्थात के लिए। तो यदा कृते शब्द सब षष्ठी विभक्ति के साथ जोड़ते हैं तो वो चतुर्थी का अर्थ प्रकट करता है। यानी हम इस वाक्य को ऐसे भी बोल सकते हैं, जननी जनकाय भोजनम ददाति। लेकिन यदि हमें चतुर्थी विभक्ति याद नहीं आ रही है और षष्ठी विभक्ति हमको पता है, क्योंकि सबसे पहले हमने षष्ठी विभक्ति ही पढ़ी थी अभ्यास करते समय, तो उसमें हम कृते शब्द जोड़ देंगे तो वो फिर चतुर्थी विभक्ति का अर्थ करेगा, संप्रदान कारक के लिए। जननी जनक के लिए यानी पिता के लिए भोजन देती है। जननी कस्य कृते भोजनम ददाति? जननी जनकस्य कृते भोजनम ददाति। अग्रे अस्ति कपोतः। समीचीनं। जनकः कपोतस्य कृते धान्यानि ददाति। जनकः कपोतस्य कृते धान्यानि अथवा अन्नानि ददाति। जनकः, अस्तु, बालिका शुनकस्य कृते भोजनं ददाति। बालिका कस्य कृते भोजनं ददाति? बालिका शुनकस्य कृते भोजनं ददाति। बालकः बालिकायाः कृते फलं ददाति। बालकः कस्याः कृते? अत्र स्त्रीलिङ्गम् अस्ति, अतः पूर्वं पुल्लिङ्गस्य अभ्यासं कुर्मः। इदानीं कः वदति? एकवारं शब्दस्तरे अभ्यासं कुर्मः। अंजलि जी, अंजलि जी वदति वा? हाँ, अहं वदामि, जैसे बालकः, भवती वदिष्यति बालकस्य कृते। स्पष्टं? हाँ, बालकः, बालकस्य कृते गायकः, गायकस्य नायकः, नायकस्य छात्रः, छात्रस्य कृते महोदयः। महोदयस्य कृते। हाँ, समीचीनं, धन्यवादः। इदानीं वाक्यस्य अभ्यासं कुर्मः। इदानीं वदति, कः वदति? यः न उक्तवान्। गैलेक्सी कौन अस्ति भाई? गैलेक्सी, गैलेक्सी से कौन ज्वाइन करोति? जी, किं नाम अस्ति? गैलेक्सी महोदय नास्ति? अस्तु, उच्यतात्। अस्तु अस्तु, चिंता नास्ति। अनुष्का आर्या जी, भवती वदति वा? रोल नंबर 14।
हाँ समीचीनम्। अहं सर हाँ, बालिका कस्य कृते भोजनं ददाति? बालिका शुनकस्य कृते भोजनं ददाति। सुन्दरम्। अग्रे चलामः। अग्रे अस्ति बालकः जनकः कस्य कृते धान्यं ददाति? जनकः कपोतस्य कृते धान्यानि ददाति। सुन्दरम्। जननी कस्य कृते भोजनं ददाति? जननी जनकस्य कृते भोजनं ददाति। जननी पुत्रः जननी कस्य भोजनं ददाति? सर जननी जननी द्वितीय शब्द अस्ति पुत्रः। जननी कस्य कृते भोजनं ददाति? जननी पुत्रस्य कृते भोजनं ददाति। सुन्दरं। जननी बालकः, तो जननी कस्य कृते भोजनं ददाति? जननी बालकस्य कृते भोजनं ददाति। सुन्दरं, बहु सुन्दरम्। एवमेव पुल्लिङ्गे भवति कृते, जनकस्य कृते। समीचीनम्। अहं रुचिनेगिजी वदति वा? 69। रुचिनेगिजी अस्ति? रुचिनेगिजी न वदति? शालिनी जी, शालिनी गोस्वामी? शालिनी जी भी न वदति। शिवानी गुप्ता जी? यस सर। हाँ जी। शब्दः अस्ति भिक्षुकः। भिक्षुकः जानन्ति? भिखारी यथा भवति, तो भिक्षुकस्य कृते भवती किं किं ददाति? वदतु। यथा अहं भिक्षुकस्य कृते भोजनं ददामि, भवती किं ददाति? अहं भिक्षुकस्य जलं ददाति। भिक्षुकस्य कृते जलं ददामि। सुन्दरम सुन्दरम। और क्या ददाति? शिवानी जी? अहं भिक्षुकस्य अहं भिक्षुकस्य कृते फलं ददामि। सुन्दरम सुन्दरम। फलं ददामि। सुन्दरम। और क्या ददाति? अहं भिक्षुकस्य कृते धनं ददामि। सुन्दरम, धन्यवादः। भिक्षुकस्य कृते भोजनं ददामि, जलं ददामि, अन्नं ददामि, पुनः वस्त्रं ददामि, धनं ददामि। धन्यवादः। अग्रे कः वदति? विकास कुमार जी वदति वा? स्वागतम्। जी आं महोदय। विकास कुमार जी, यथा राजा अस्ति नृपः, नृपस्य कृते भवान् किं ददाति? अहं नृपस्य कृते मुद्रा ददामि। मुद्रा ददामि। बहु सुन्दरम्। और क्या ददाति? अहं नृपस्य कृते वस्त्रं ददामि। सुन्दरम्। अहं नृपस्य कृते धनं ददामि। सुन्दरम्। अहं नृपस्य कृते अन्नं ददामि। नृपस्य कृते अन्नं ददामि। सुन्दरम्। अहं नृपस्य कृते भोजनं ददामि। सुन्दरं, धन्यवादः। नृपस्य कृते, सस्य न, नृपस्य कृते। तो ऐसे ही पुल्लिंग मध्ये स्मरणं कुर्वन्तु। अग्रे किञ्चित् स्त्रीलिङ्गे पश्यामः। अनुश्री डिम्रिजी आगच्छति वै? एडमिट करो। अस्तु। आज विलम्बेन आगच्छन्ति छात्राः। चलतु। इदानीं स्त्रीलिङ्गं पठामः। हरि ओम। हाँ जी, बाद में बात करूं। हैं?
पुस्तकं ददाति इदानीं कस्याः कृते पुल्लिङ्गे कस्य कृते स्त्रीलिङ्गे कस्याः कस्याः कृते पुस्तकं ददाति बालिकायाः कृते पुस्तकं ददाति अस्तु पन्तमहोदयजी वदति वा किमपि म्यूट् कृतवान् अहम् पुत्रः जनन्या जी महोदय बोलिए गुरुदेव पूर्वमेव भवतः मैक् आफ् कृतवान् कृपया पुनः वदतु अस्तु अस्तु पुत्रः जनन्याः कृते उपहारं ददाति पुत्रः कस्याः कृते उपहारं ददाति समीचीनं तो पुत्रः जनन्याः कृते उपहारं ददाति जननी कस्याः कृते भोजनं पचति जननी पुत्र्याः कृते भोजनं पचति स्पष्टं तो पुल्लिङ्गे कस्य कृते स्त्रीलिङ्गे कस्याः कृते स्पष्टम् एवं कुर्मः यानी पुत्रः जनन्याः कृते उपहारं ददाति कस्याः कृते उपहारं ददाति जनन्याः कृते इदानीं किञ्चित् स्त्रीलिङ्गस्य अभ्यासं कुर्मः यथा महिला महिलायाः कृते अभ्यासं कुर्मः कः वदति शिवानी जी रोल नंबर 87 वदति वा शिवानी जी रोल नंबर 87 हाँ जी अहं शब्दं वदामि भवती कृते योजयतु उदाहरणं यथा अहं वदामि महिला भवती वदतु महिलायाः कृते स्पष्टं यस सर सुन्दरं महिला महिलाः कृते महिलायाः कृते बालिका बालिकाः कृते छात्रा छात्रायाः कृते सुन्दरम् एवमेव गायिका गायिकाः कृते गायिकायाः कृते नायिका नायिकायाः कृते सुन्दरम् पुनः अग्रे अस्ति अध्यापिका अध्यापिकाः कृते क्रीडिका क्रीडिकायाः कृते चालिका चालिकायाः कृते नायिका नायिकायाः कृते धाविका धाविकायाः कृते आरक्षिका आरक्षिकाः कृते आरक्षिकायाः कृते धन्यवादः इदानीं वाक्यं वक्तुं शक्नोति वा साक्षी उपाध्यायजी स्वागतं भवती वदति वा 74 साक्षी उपाध्याय न वदति निशा यादव जी निशा यादव जी भी न वदति हाँ निशा यादव जी हाँ यथा किमस्ति जननी जननी जानन्ति माता ठीक है तो भवती जनन्याः कृते किं किं ददाति चिन्तयतु भवत्याः जनन्याः जन्मदिवसः अस्ति तो भवती किं किं ददाति अहं जनन्या कृते उपहारं ददामि अहं जनन्या कृते वस्त्रं ददामि सुन्दरम् अहं जनन्या कृते मिष्टान्नं ददामि सुन्दरम् अहं जनन्या कृते पुस्तकं ददामि सुन्दरम् सुन्दरं सुन्दरं धन्यवादः
IC20 जी वदति वा? जी सर। हाँ जी। भवती कुत्र पठति? पतंजलि आयुर्वेदिक यूनिवर्सिटी। अस्तु, पतञ्जलि आयुर्वेदमध्ये। चिन्तयतु शिक्षकदिवसः अस्ति, समीचीनं? जी तो जी भवती सर। स्वशिक्षकस्य शिक्षक न स्त्रीलिङ्गे शिक्षिकायाः कृते किं किं ददाति? अहं शिक्षिकायाः कृते लेखनीं ददामि। हम्म, अहं शिक्षिकायाः कृते पुस्तकं ददामि। अहं हम्म, शिक्षिकायाः कृते उपहारं ददामि। अहं शिक्षिकायाः कृते वस्त्रं ददामि। अहं शिक्षिकायाः कृते अ, अहं शिक्षिकायाः कृते लेखनी ददामि। लेखनीं ददामि। अहं शिक्षिकायाः कृते पर्याप्तं पर्याप्तं, बहुत कुछ दे दिया, इतना बहुत है। धन्यवादः। अग्रे चलामः। अस्तु महोदय, पञ्चनिमेषाः शेषः अस्ति महोदय। अटेण्डेन्स् प्रेषितवान्? इदानीमहं पृच्छामि एकनिमेषः। अस्तु, अहं रिकार्ड् इदानीं स्टाप् करोमि।